श्री राम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामो वरानने। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहिता निशाचरचमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर भो राम मामुद्धर। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्री गुरुचरण कमलेभ्यो नमो नमः। मान्याः महतः प्रमोदस्य शुभावसरोऽयं यत् संस्कृत सप्ताह महोत्सवस्य शुभावसरे अस्माकं गुरूणाम् आचार्याणां राम मनोहर मिश्र गुरुचरणानां स्मृतौ संस्कृत शौर्यम् इति नामके फेसबुक पटले भूति पदार्थ इति विषयम् आधारीकृत्य व्याख्यानमाला प्रचलति। अत्र अध्यक्षाः वर्तन्ते अस्माकं गुरुकल्पाः श्रीमन्तः आचार्य रमाकान्त पाण्डेय महोदयाः। तेषां चरणयोः प्रणतिततिं विनिवेद्य अथ च अस्माकं ये साक्षात् गुरुवः आचार्याः राम मनोहर मिश्र गुरुचरणाः तेषां चरणयोः प्रणतिततिं प्रणामाञ्जलिं विनिवेद्य स्वकीयं व्याख्यानं प्रारभे। ततः प्राक् किञ्चित् अस्माकं गुरोः विषये अपि वक्तव्यम्। अस्माकं गुरुचरणाः एतादृशाः आसन्। ते अत्यन्तं छात्रवत्सलाः आसन्। ते छात्रान् सम्यक् पाठयन्ति। यदा छात्राः तेषां पार्श्वे गच्छन्ति स्म तदानीं ते सम्यक् पाठयन्ति स्म। मम अत्यन्तं सौभाग्यम् आसीत् यत् तेषां चरणयोः पार्श्वे उपविश्य अस्माभिः अपि अध्ययनं विहितम्। तत्र प्रौढमनोरमा ग्रन्थः सप्तरत्नम् आदाय तेषां पार्श्वे अहम् अधीतवान्। अथ च तेषां पार्श्वे लघुशब्देन्दुशेखरं ग्रन्थम् अपि पठितवान्। तेषां पार्श्वे परिभाषेन्दुशेखर ग्रन्थमपि अहं पठितवान्। अथ च व्युत्पत्तिवाद ग्रन्थोऽपि मया तेषां पार्श्वे अधीतं। व्युत्पत्तिवाद ग्रन्थोऽपि अधीतः। एते सर्वेऽपि ग्रन्थाः तेषां बुद्धौ आसन्। ग्रन्थस्य यावत्यः पङ्क्तयः ताः सर्वाः अपि पङ्क्तयः तेषां गुरुचरणानां बुद्धौ आसन्। न केवलं ग्रन्थस्य विशेषतः विशिष्य टीकायां तेषाम् अद्भुतं पाण्डित्यम् आसीत्। यदा ते पाठयन्ति स्म तदानीं सटीकं ग्रन्थं ते पाठितवन्तः।
व्युत्पत्तिवाद ग्रन्थः भवेत् तत्र व्युत्पत्तिवाद ग्रन्थे जया टीकामादाय ते मां पाठितवन्तः। अथ च परिभाषेन्दुशेखर ग्रन्थं ते भूति टीकामादाय पाठितवन्तः। भूति टीकायां तेषां गुरुचरणानाम् अत्यन्ता प्रीतिः आसीत्। अतः भूतिपदार्थाः सर्वे भूतिपदार्थाः तेषां बुद्धौ तेषां कंठे आसन्। तादृशा भवन्ति अस्माकं गुरुचरणाः। तेषां गुरुचरणानां चरणयोः प्रणतिप्रतिं प्रणामाञ्जलिं विनिवेद्य स्वकीयं व्याख्यानं प्रस्तौमि। मम व्याख्यानस्य विषयः वर्तते नानुबन्धकृतमने कालत्वम् इति परिभाषा मम व्याख्यानस्य विषयः वर्तते। नानुबन्धकृतमने कालत्वम् इति परिभाषा विषये बिन्दुद्वयम् आधारीकृत्य अहं वक्तुं कामये। तत्र प्रथमः बिन्दुः वर्तते मूल पदार्थ विमर्शात्मकः बिन्दुः। अपरश्च पदार्थः वर्तते भूति पदार्थ विमर्शात्मकः बिन्दुः। बिन्दुद्वयम् आधारीकृत्य अहं वक्तुम् इच्छामि, स्वकीयं व्याख्यानं दातुम् इच्छामि। तत्र आदौ मूल पदार्थ विमर्शः मूल पदार्थ विमर्शात्मकः यः प्रथमः बिन्दुः तं प्रथमं बिन्दुम् आधारीकृत्य स्वकीयं विचारं प्रस्तौमि। मान्याः अनुबन्धानाम् एकान्तत्व अनेकान्तत्व विषये परिभाषेन्दुशेखरे नागेशेन परिभाषा द्वयं लिखितम्। तत्र एका परिभाषा अनेकान्ता अनुबन्धा इति। अनेकान्तानुबन्धा इति परिभाषायाः अर्थो वर्तते जे अनुबन्धाः सन्ति, जे इतसंज्ञकाः वर्णाः सन्ति, ते इतसंज्ञकाः वर्णाः अनुबन्धाः अवयवाः न भवन्ति, अनवयवाः सन्ति, अनेकान्ताः भवन्ति इति अनेकान्तानुबन्धा इति परिभाषायाः सामान्यः अर्थः। अथ च द्वितीया परिभाषा वर्तते एकान्तानुबन्धा। एकान्तानुबन्धा इति परिभाषायाः अर्थो वर्तते अनुबन्धाः इति संज्ञकाः वर्णाः अवयवाः भवन्ति, अवयवत्वेन वर्तन्ते। जे इति संज्ञकाः वर्णाः वर्तन्ते ते अवयवाः भवन्ति। अनुबन्धाः बोधका अवयवाः बोधके उपलम्भात् अन्यत्र अनुपलम्भात् इति व्यतिरेक व्याप्तेः एकान्तानुबन्धाः इति परिभाषा सिद्धा भवति। अयम् एकान्तानुबन्धा इति पक्षः अथ च अनेकान्तानुबन्धा इति पक्षश्च मूले एव प्रतिपादितो विद्यते। भूतिकारेण महान् शास्त्रार्थः कृतः अस्ति अत्र, तत्र न गच्छामि। तत्र एतयोः द्वयोः पक्षयोः कः पक्षः ज्यायान् कः पक्षः श्रेयान् इति जिज्ञासायां मूले एव नागेशेन लिखितं यत् एकान्तानुबन्धा इति पक्ष एव ज्यायान्। अर्थात जे अनुबन्धाः सन्ति ते अनुबन्धाः अवयवाः भवन्ति इति पक्ष एव परिभाषेन्दुशेखरे
सिद्धांतितः। एकांतानुबंधा इति परिभाषा स्वीकारे यदि अनुबंधाः अवयवाः भवन्ति इति पक्ष स्वीकारे त्रयः दोषाः समापतन्ति। तेषां त्रयाणां दोषाणां निराकरणाय परिभाषा त्रयं परिभाषेन्दुशेखरे स्वीक्रियते। तत्र प्रथमा परिभाषा वर्तते नानुबन्धकृतमने कालत्वम् इति एका परिभाषा। द्वितीया परिभाषा वर्तते नानुबन्धकृतमने जन्तत्वम्। अथ च तृतीया परिभाषा वर्तते नानुबन्धकृतम् असारूप्यम् इति त्रयाणां दोषाणां निराकरणाय एताः तिस्रः परिभाषाः स्वीक्रियन्ते। फलमुख गौरवं न इति कृत्वा एताः तिस्रः परिभाषाः स्वीक्रियन्ते। व्याख्यातं वर्तते परिभाषेन्दुशेखरे। मम व्याख्यानस्य विषयः प्रथम दोषम् आदाय प्रथमा परिभाषा जा वर्तते नानुबन्धकृतमने कालत्वम् इति जा परिभाषा तां वर्तते। तत्र नागेशः परिभाषेन्दुशेखरे तावत् परिभाषायाः आदौ मूलं भवति, तदनन्तरं परिभाषा भवति, तदनन्तरं ज्ञापकं भवति, तदनन्तरं ज्ञापकस्य चारितार्थ्यं भवति, तदनन्तरं परिभाषायाः फलनिरूपणं भवति। एतादृशः कश्चन क्रमः परिभाषेन्दुशेखरे विहितः वर्तते। अतः आदौ अवतरणम् आदाय किञ्चित् प्रस्तूयते मूलमादाय। तत्र मूले नागेशः लिखति, अवतरणत्वेन लिखति। किं लिखति कि ननु एकान्तत्वे अने कालत्वादेव औषादीनां सर्वादेशत्वसिद्ध्या अनेकाल सूत्रे सिद्धग्रहणं व्यर्थम् अत आह नानुबन्धकृतमने कालत्वम्। सिद्धग्रहणम् एव एतत् ज्ञापकम्। तेन अर्वण स्त्री इत्यादेन न सर्वादेशत्वम्। अस्य कः भावः अवतरणस्य, कः हार्दः भावः, किं वा तात्पर्यं तत् मया प्रतिपाद्यते। इदानीम् अस्माकं ये अवयवाः वर्तन्ते ते अवयवाः ये अनुबन्धाः सन्ति ते अनुबन्धाः अस्माकम् इदानीम् अवयवाः सन्ति। तर्हि अष्टौ इति रूपं साधयितुं भगवता पाणिनिना एकं सूत्रं लिखितम् अष्टाभ्य औष इति। अष्टाभ्य औष इति सूत्रेण अष्टौ इति रूपं सिद्धं भवति। अष्टन शब्दात् प्रथमायाः बहुवचने जस प्रत्यये अष्टन जस इत्यवस्थायाम् अष्टन अस इत्यवस्थायाम् अष्टाभ्य औष इति सूत्रेण औषादेशः सित्वात् संपूर्णस्य जसः स्थाने विधीयते। ततः प्राक् अष्टौ इति रूपं साधयितुं किञ्चित् रहस्यमस्ति। तदपि अस्माभिः ध्येयं, तदपि अस्माभिः ज्ञातव्यं। किञ्च तद् रहस्यं तदानीम् उच्यते अष्टन अस् इत्यवस्थायां नकारस्य आत्वं भवति। आत्वं केन सूत्रेण भवति? अष्टन आविभक्तौ इति सूत्रेण आत्वं भवितुं नार्हति। कथम् आत्वं भवितुं नार्हति? यतोहि अष्टन आविभक्तौ इति सूत्रे रायो हलि इति परसूत्रात् हलिपदस्य अपकर्षो जायते। हलादौ विभक्तौ एव अष्टन आविभक्तौ इति सूत्रेण आत्वं भवति।
इदानीं अयं जस् प्रत्ययः हलाद् विभक्तिः नास्ति, अजाद् विभक्तिः अस्ति। तर्हि अजादौ विभक्तौ आत्वं भवितुं तेन सूत्रेण अष्टन आविभक्तौ इति सूत्रेण आत्वं भवितुं नार्हति। तर्हि आत्वं केन भवति नकारस्य? तदानीं अष्टाभ्य औस इति सूत्रे भट्टो जिदीक्षितेन लिखितं यत् अष्टाभ्य इति वक्तव्ये अष्टाभ्य इति कृतात्वनिर्देशः ज्ञापकं भवति यत् जस्ससोर् विषये अष्टनः आत्वं भवति। तात्पर्यमिदम् अस्ति, अयं भावः वर्तते, अयं भावः अस्ति यत् अष्टनः यद् आत्वं वर्तते तच्च आत्वं वैकल्पिकम् आत्वम् अस्ति। अष्टनो दीर्घात् इति एकं स्वरस्य सूत्रमस्ति, तेन तत्रत्यं दीर्घग्रहणमेव ज्ञापयति। अष्टनः आत्वं वैकल्पिकम् आत्वम् अस्ति। तर्हि यदि वैकल्पिकम् आत्वम् अस्ति तर्हि अष्टाभ्यः इत्यपि रूपं साधु, अष्टाभ्यः इत्यपि रूपं साधु वर्तते। अष्टाभ्यः इति उच्चारिते सति लाघवं भवति, अतः लाघवात् अष्टाभ्यः औस् इति सूत्रे अष्टाभ्यः औस् इति वक्तव्यमासीत्। अष्टाभ्यः औस् इत्यस्य स्थाने अष्टाभ्यः इति कृतात्व निर्देशः यः कृतः वर्तते तेन निर्देशेन ज्ञायते यत् जस्ससोर् विषये आत्वं भवति। तर्हि इदानीं ज्ञापकात् अष्टन अस इत्यवस्थायां नकारस्य ज्ञापकात् आत्वे अष्टा अस इत्यवस्थायाम् अष्टाभ्य औस इति सूत्रेण अनेकाल सित् सर्वस्य इति सित् ग्रहण सित्वात् औसादेशः सम्पूर्णस्य जसः स्थाने भवति। तर्हि अष्टा औ इत्यवस्थायां वृद्धौ च सत्याम् अष्टौ इति इष्टं रूपं सिद्धं भवति। इदानीं सन्देहः भवति, अत्रापि सन्देहः यत् अष्टाभ्य इत्यत्र पंचमी निर्देशः वर्तते। तर्हि पंचमी निर्देशः यत्र भवति तत्र आदेः परस्य सूत्रस्यापि प्रवृत्तिर्भवति। तर्हि आदेः परस्य सूत्रेण आदेः अकारस्य स्थाने अयम् औस् आदेशः कथं न भवति? तदानीं टीकाकारैः समाहितं वर्तते यत् परत्वात् अर्थात विप्रतिषेधे परम कार्यम परत्वात् परस्य सूत्रस्य बलियस्त्वं भवति। अतः अनेकाल्सित् सर्वस्य इति सूत्रं परम सूत्रमस्ति, आदे परस्य इति सूत्रं पूर्वं सूत्रमस्ति। परत्वात् आदे परस्य इति सूत्रं प्रबाध्य अनेकाल्सित् सर्वस्य इति सूत्रेण अयम् औस् आदेशः सित्वात् सर्वादेशो भवति इति सिद्धान्तः। इदानीं सन्देहः भवति यत् अस्माकं यः अनुबन्धः वर्तते औस् इत्यत्र यः सकारः तं सकार रूपम् अनुबन्धम् आदाय अनुबन्ध एकान्तः अस्ति, अवयवः भवति। तर्हि अनुबन्ध अवयवः तर्हि सकार अवयवो भविष्यति। तर्हि सकार रूपानुबन्ध सकारानुबन्ध रूपम् अवयवम् आदाय औस् आदेशः अनेकाल भविष्यति। तर्हि अनेकाल्त्वादेव सर्वादेशः सिद्ध आसीत्। पुनश्च अनेकाल्सित् सर्वस्य इति सूत्रे सित् ग्रहणं किमर्थं कृतमस्ति? अथवा यत्र कुत्रापि सकारः अनुबन्धत्वेन स्वीकृतः वर्तते तत्र सर्वत्रैव सकार रूपम् अनुबन्धम् अवयवम् आदाय अनेकाल भविष्यति आदेशः। अतः अनेकाल्त्वादेव सर्वादेशः सिद्धः।
पुनः अनेकाल सिद्ध सर्वस्य इति सूत्रे सिद्ध ग्रहणम किमर्थम इदमेव सिद्ध ग्रहणम व्यर्थम सत् ज्ञापयति नानुबंध कृतमने कालत्वम नानुबंध कृतमने कालत्वम इति परिभाषाम् इमाम ज्ञापयति। तर्हि अत्र उच्यते नानुबंध कृतमने कालत्वम इति परिभाषा यदा ज्ञाप्यते तदानीं स्वांसे चारितार्थ्यं सिद्धग्रहणस्य कथं भवति तदानीम् उच्यते इदानीं परिभाषायाः यदा ज्ञापनं भवति तदानीं स्वांसे चारितार्थ्यं सिद्धग्रहणस्य भवति। कथं स्वांसे चारितार्थ्यं तदानीम् उच्यते इदानीं सिद्धग्रहणेन नानुबंध कृतमने कालत्वम् इति परिभाषा ज्ञाप्यते। इति परिभाषा यदा वर्तते तदानीम् अनुबंधं निष्कास्य अस्माभिः द्रष्टव्यं यत् आदेशः अनेकाल अस्ति अथवा अनेकाल नास्ति, एकाल अस्ति। अनुबंधं निष्कास्य एव अस्माभिः द्रष्टव्यम्। अनुबंधं निष्कास्य यदि कश्चन अनेकाल वर्तते तदानीम् एव स अनेकाल। अनुबंधम आदाय कश्चन अनेकाल न भवति। तर्हि परिभाषायां सत्याम् इदानीं सकार रूपम अनुबंधम निष्कास्य यदि वयं पश्यामः तर्हि औकारः अवशिष्यते। तर्हि अयम् औस् आदेशः अनेकाल न भवति। तर्हि अनेकाल्त्वाभावात् सर्वादेशस्य प्राप्तिर्नास्ति। तर्हि सर्वादेशं विधातुम् इदानीम् अनेकाल सिद्ध सर्वस्य इति सूत्रे सिद्ध ग्रहणं सार्थकं भवति। इदमेव स्वांसे चारितार्थ्यम् उच्यते। तर्हि स्वांसे चारितार्थ्यं ज्ञापकं तदेव परं यत् स्वांसे चारितार्थ्यं वचन सिद्धि फलम् अन्यत्र। तर्हि इदानीं ज्ञापक स्वांसे चारितार्थ्यं भवद्भिः सर्वैः दृष्टं वचन सिद्धि अपि दृष्टा सिद्धग्रहणं व्यर्थं सत् नानुबंध कृतमने कालत्वम् इति वचनं ज्ञापयति। तेन नानुबंध कृतमने कालत्वम् इति वचन सिद्धिर्भवति। फलम् अन्यत्र। तर्हि फलं किमस्ति? तर्हि फलम् उच्यते अरवन्तौ अस्याः परिभाषायाः फलमस्ति अरवन्तौ अरवन्तः अरवता इत्यादीनि रूपाणि फलत्वेन वर्तन्ते। अरवन्तौ कथं सिद्धं भवति? यतो हि परिभाषेन्दुशेखरे तावत् प्रयोगाः एव वर्तन्ते। यदि प्रयोगानां सिद्धिर् नागता भवति तदानीं परिभाषेन्दुशेखरस्य हार्दभावः प्रकाशितो न स्यात्, प्रकाशितो न भविष्यति। अतः प्रयोग सिद्धि आवश्यकी भवति। अतः फलत्वेन अरवन्तौ अरवन्तः इत्यादीनि रूपाणि सन्ति। तर्हि अरवन्तौ इति रूपस्य सिद्धिः कथं? तर्हि अरवन् शब्दात् प्रथमायाः द्विवचने औ विभक्तौ अरवन् औ इत्यवस्थायाम् एकं सूत्रमस्ति अरवणस्त्रसावनयः इति सूत्रेण त्रि आदेशो भवति। त्रि इत्यत्र ऋकारः अनुनासिकः अतः अनुबन्धः। तर्हि ऋकारः अनुबन्धः वर्तते। तर्हि ऋकारम् अनुबन्धं यदि निष्कास्य वयं पश्यामः तर्हि तकाररूपः त्रिजः आदेशः अर्थात् अथवा तकाररूपः जः आदेशः स तकाररूपः आदेशः अनेकाल नास्ति। अतः अनेकाल नास्ति नानुबन्धकृतमनेकालत्वम् इति परिभाषया नानुबन्धकृतमने कालत्वम् इति परिभाषायाः प्रवृत्तौ सत्याम् अयं तकाररूपः जः आदेशः स तकाररूपः आदेशः तावत् अन्त्यस्य स्थाने भवति अनेकाल्त्वाभावात्। अतः अन्त्यस्य स्थाने अन्त्यस्य नकारस्य स्थाने तकारादेशे अरवत् औत्वस्थायाम् उगितचाम सर्वनाम स्थाने अधातोः
इति सूत्रेण नुमागमे अरवन्तौ अरवन्तः जसि अरवन्तः तर्हि अरवन्तौ अरवन्तः इत्यादीनि रूपाणि सिद्धानि भवन्ति। नानुबन्धकृतमनेकाल्त्वम् इति परिभाषा यदि न स्यात् तर्हि त्रि आदेशः अनेकाल भविष्यति। त्रि आदेशः अनेकाल भविष्यति तर्हि अनेकाल्त्वात् सर्वादेशः स्यात्। सम्पूर्णस्य अरवन शब्दस्य त्रि आदेशः स्यात्। सम्पूर्णस्य त्रि इत्यस्य सम्पूर्णस्य अरवन इत्यस्य त्रि आदेशो न भवति। यतो हि इदानीम् अस्माकं नानुबन्धकृतमनेकाल्त्वम् इति इयं परिभाषा वर्तते। अस्मात् कारणात् सम्पूर्णस्य अरवन इत्यस्य स्थाने तकार रूप आदेशो न भवति। तर्हि अरवन्तौ अरवन्तः इत्यादीनि फलत्वेन वर्तन्ते। इदानीं कश्चन या कंचन मूल पदार्थं विमृश्य इदानीं भूति पदार्थम् आदाय किंचित समुपस्थाप्यते। मान्याः अनेकालसित सर्वस्य इति सूत्रस्थ सिद्ध ग्रहणम एव ज्ञापकम् इति मूले लिखितं। मया पूर्वम् उक्तमासीत् यत् नागेशेन मूले लिखितं यत् नानुबन्धकृतमनेकाल्त्वम् इति परिभाषायाः ज्ञापकं किमस्ति तर्हि लिखति अनेकालसित सर्वस्य सिद्ध ग्रहणम एव एतत् ज्ञापकम्। तर्हि सिद्ध ग्रहणम एव एतत् ज्ञापकम्। तर्हि एवकारम् आदाय भूतिकारेण तावत् कश्चन पदार्थः समुपस्थापितः भूतिकारेण। तं पदार्थम् इदानीं समुपस्थापये अहं। तं पदार्थं किं लिखितं? मूले नागेशेन लिखितं सिद्ध ग्रहणम एव ज्ञापकम्। भूतिकारः लिखति एवकारः अवधारणार्थकः नास्ति, निर्धारणार्थकः नास्ति। एवकारः अप्यर्थकः वर्तते। अर्थात केवलेन सिद्ध ग्रहणेन परिभाषायाः नानुबन्धकृतमनेकाल्त्वम् इति परिभाषायाः ज्ञापनं भवितुं नार्हति। अपितु न लपि इति सूत्र सहकारेण सिद्ध ग्रहणेन नानुबन्धकृतमनेकाल्त्वम् इति परिभाषायाः ज्ञापनं भवितुम् अर्हति। केवलेन एकाकिना सिद्ध ग्रहणेन नानुबन्धकृतमनेकाल्त्वम् इति परिभाषायाः ज्ञापनं भवितुं न शक्यते। न लपि इति सूत्रस्यापि साहाय्यम् अपेक्षते। न लपि इति सूत्र सहकारेण तावत् सिद्ध ग्रहणेन इदानीं परिभाषा ज्ञाप्यते। न लपि इति सूत्रस्य साहाय्यं न स्यात्। यावत् न लपि इति सूत्रस्य साहाय्यं न स्यात् तावत् सिद्ध ग्रहणेन एकाकिना परिभाषायाः ज्ञापनं भवितुं नार्हति। कः भावः? किं तात्पर्यं भूतिकारस्य? तर्हि इदानीं तं भूतिपदार्थम् आदाय किञ्चित् उपस्थाप्यते। मान्याः इदानीं जल अवतरणं दत्तम् अष्टाभ्य औष इति अष्टौ इत्यत्र औष आदेशः सम्पूर्णस्य जस्सो स्थाने अनेकाल्त्वादेव भवितुमर्हति इति अवतरणे उक्तमासीत्। इदानीम् उच्यते कि अयं यः औष आदेशः वर्तते स च औष आदेशः तावत् अतः सिद्धग्रहणं व्यर्थम् आसीत्। इदानीम् उच्यते अनेकाल्त्वात् सिद्धं सिद्धग्रहणं व्यर्थम् अनेकाल्त्वात् सिद्धम् आसीत् सिद्धग्रहणं व्यर्थं सत् ज्ञापयति परिभाषाम् इमाम्। तदानीम् उच्यते कि नहीं भो सिद्धग्रहणं व्यर्थं नास्ति।
सिद्धग्रहणं सार्थकम् अस्ति। कथं सार्थकं? तर्हि एकः प्रयोगः वर्तते व्याघ्रपादिति। व्याघ्रपादिति पदस्य सिद्धिः कथं भवति? तर्हि व्याघ्रस्य पादौ इव पादौ यस्य सः व्याघ्रपाद। व्याघ्रस्य इति फलितार्थ कथनमस्ति, व्याघ्रपादौ इव पादौ यस्य सः इत्येव विग्रहः वर्तते। व्याघ्रस्य पादौ इव पादौ व्याघ्रस्य इति यदुच्यते तत् फलितार्थ कथनमस्ति भवेन्नाम। तर्हि व्याघ्रपादौ इव पादौ यस्य सः इति विग्रहे कृते व्याघ्रपादस्य लोपो अहस्त्यादिभ्यः इति सूत्रेण पादशब्दस्य अन्तिमः यः अकारः वर्तते तस्य अन्तिमस्य अकारस्य पादस्य लोपो अहस्त्यादिभ्यः इति सूत्रेण लोपो भवति। तर्हि स्वादिकार्ये कृते सति व्याघ्रपाद इति रूपं सिद्धं भवति। इदानीम् उच्यते कि लोपशब्दः यः वर्तते स लोपशब्दः अनेकाल अस्ति। लोपशब्दस्य अभावरूपः यः अर्थः वर्तते, लोपशब्दस्य कः अर्थः? तर्हि अभावरूपः अर्थः। तर्हि लोपशब्दस्य अभावरूपः यः अर्थः स अभावरूपः तस्मिन् अभावरूपे अर्थे अननास्ति इति कृत्वा अनेकाल्त्वं नास्ति। अस्मात् कारणात् बोधकः लोपशब्दः अनेकाल अस्ति। ल ओ प अ बोधकः लोपशब्दः अनेकाल। लोपशब्दस्य च अर्थः कः अस्ति? अदर्शनं लोपः, अभावरूपः अर्थः। तर्हि बोध्यज अभावरूपः अर्थः स अभावरूपः अर्थः अनेकाल नास्ति। तर्हि बोधकस्य अनेकाल्त्वं गृह्यते अथवा बुद्धस्य अनेकाल्त्वं गृह्यते। तर्हि व्याघ्रपाद इत्यत्र यदि बोधकस्य अनेकाल्त्वं स्वीकृतं स्यात् तर्हि बोधकः लोपशब्दः अनेकाल अस्ति एव। तर्हि बोधकस्य अनेकाल्त्वम् आदाय यदि अनेकाल सिद्ध सर्वस्य इति सूत्रस्य प्रवृत्तिः स्यात् तर्हि अयं लोप आदेशः पादस्य लोपो अहस्त्यादिभ्यः इति सूत्रेण विहितः लोपः अन्तस्य स्थाने न स्यात्, किन्तु अन्तस्य स्थाने भवति। व्याघ्रपाद इति रूपम् अस्मात् कारणादेव भवति। व्याघ्रपाद इति रूपम् अस्मात् कारणादेव भवति, यतोहि अयं लोपः अन्तिमस्य अकारस्य स्थाने भवति, सम्पूर्णस्य पादस्य लोपो न भवति। यदि बोधकस्य अनेकाल्त्वम् आदाय सर्वादेशः स्यात् तर्हि बोधकः तु अनेकाल अस्ति, बोध्यः अनेकाल नास्ति। तर्हि किन्तु महाभाष्यकारेण किं कृतं? व्याघ्रपाद इति रूपं साधितं पादस्य लोपो अहस्त्यादिभ्यः इत्यनेन। तर्हि अन्त्यस्य लोपः विहितः। अस्माकं परम्परायाम् अन्तस्यैव लोपो भवति, अतएव व्याघ्रपाद इति रूपं सिद्धं भवति। अस्माकं परम्परायाम् इति उच्यते, अर्थात् व्याकरण परम्परायाम् अन्तस्य लोपो भवति। तर्हि संपूर्ण यदि बोधकस्य अनेकाल्त्वम् आदाय सर्वादेशः स्यात् तर्हि अयं लोपः अपि सर्वादेशः स्यात्। तर्हि इत्थं व्याघ्रपाद इति प्रयोगानुरोधेन ज्ञायते यत् बोधकस्य अनेकाल्त्वम् आदाय अनेकाल सिद्ध सर्वसिद्ध सूत्रस्य प्रवृत्तिर् न भवति, बोध्यस्य अनेकाल्त्वम् आदाय सर्वादेशः भवति, बोधकस्य तावत् अनेकाल्त्वम् आदाय सर्वादेशो न भवति इति तावत् व्याघ्रपाद इति प्रयोगं दृष्ट्वा अनुमातुं शक्यते, वक्तुं शक्यते। एवं प्रकृतेऽपि बोधकः कः अस्ति? तर्हि अष्टौ प्रकृतेऽपि अर्थात् अष्टौ इत्यत्रापि अष्टौ इत्यत्र बोधकः अष्टाभ्यः औस् इत्यनेन विहितः जः औस् आदेशः। तर्हि औस् इति बोधकः, औ इति बोध्यः। तर्हि बोधकः जः
वर्तते स अनेकाल, बुद्ध्या च वर्तते स अनेकाल नास्ति। बोधक एव अनेकाल, तर्हि बोधकस्य अनेकाल्त्वम् आदाय एव अनेकाल्त्वात् सिद्धमासीत् कि अनेकाल्त्वात् सर्वादेश सिद्ध, सिद्धग्रहणं व्यर्थं, व्यर्थं सत्ज्ञापयति नानुबन्धकृतम् अनेकाल्त्वम् इति। इदानीम् उच्यते बोधकस्य अनेकाल्त्वम् अस्माभिः न दृश्यते, बुद्धस्य अनेकाल्त्वं दृश्यते। बुद्ध्यः अत्रापि बुद्ध्यः च औकारः वर्तते, स बुद्ध्यः औकारः अनेकाल नास्ति, अनेकाल नास्ति। अतः अनेकाल्त्वात् सर्वादेशः भवितुं नार्हति, तदर्थं सूत्रे सिद्धग्रहणम् आवश्यकम्। अतः सिद्धग्रहणं व्यर्थं नास्ति। यदि सिद्धग्रहणं व्यर्थं नास्ति तर्हि सिद्धग्रहणं व्यर्थं सत् परिभाषायाः ज्ञापकं भवितुं नार्हति, तर्हि सिद्धग्रहणं सार्थकमेव। तदानीम् उच्यते कि एवं नास्ति भो, अत्रापि एतादृशः इदं विचारणीयम्, एतादृशः कश्चन विचारः कर्तव्यः यत् अयं च औष आदेशः, औष इत्यस्य औष इति आदेशः वर्तते, तत्र तस्य लोपः इति सूत्रेण किं सकारस्य लोपः विधीयते किं? तदानीम् उच्यते नहि, अस्माकं व्याकरण सिद्धान्ते किमस्ति? अस्माकं व्याकरण सिद्धान्ते सर्वे सर्वपदादेशाः दाक्षी पुत्रस्य पाणिनेः एक देश विकारे ही नित्यत्वं नोपपद्यते। अर्थात सर्वे सर्वपदादेशाः सर्वस्य स्थाने सर्वः आदेशः भवति। अर्थात इको इति सूत्रेण इकारस्य स्थाने यकारः न विधीयते। यदि इकारस्य स्थाने यकारादेशः विहितः स्यात् इको यणच् इति सूत्रेण, तर्हि नित्यत्वं शब्दस्य नित्यत्वं न स्यात्। वैयाकरणानां यः राद्धान्तः, यः सिद्धान्तः, स सिद्धान्तः विरुद्धेत्। अतः शब्द नित्यत्वान्यथानुपत्या किं भवति? इको यणचि इति शास्त्रेण किं क्रियते? इको यणचि इति शास्त्रेण अजप व्यवहित पूर्वत्व विशिष्ट इकः स्थाने यण उच्चारणीयं स साधु। तर्हि साधुत्वम् असाधुत्वं प्रतिपाद्यते। तद्वत् यथा इको यणचि इति सूत्रेण साधुत्वं प्रतिपाद्यते, तद्वत् अत्रापि न केवलम् इको यणचि इति शास्त्रेण अस्माकं यानि अपि सूत्राणि सन्ति तानि सर्वाणि अपि सूत्राणि साधुत्वपराणि सन्ति। अर्थात् साधुत्वमेव प्रतिपादयन्ति, साधुत्वं प्रतिपादयन्ति। अस्मात् कारणात् प्रकृतेऽपि तस्य लोप इति सूत्रेण किं क्रियते? तस्य लोप इति सूत्रेण औस स्थाने औकारः आदेशः विधीयते। तर्हि औस इत्यस्य स्थाने औकारः आदेशः विधीयते, तर्हि किं भविष्यति? तदानीम् उच्यते इदानीं सिद्धग्रहणं व्यर्थं भविष्यति, व्यर्थं भूत्वा ज्ञापकं भवितुमर्हति। कथं? तर्हि औस इति बोधकः अनेकाल अस्ति। तर्हि औस इति बोधकः, औस इति बोधके यद् अनेकाल्त्वं वर्तते तद् अनेकाल्त्वम् आदेशे बुद्धे औकारे स्थानिवदादेशो अनल विधौ इति सूत्रेण आनीयते। बोधकस्य अनेकाल्त्वम् आदेशे आनीयते स्थानिवद भावेन। तर्हि स्थानिवद भावेन अनेकाल्त्वम् इदानीम् अस्माकम् औकारः आदेशो भविष्यति। अतः स्थानिवद भावेन अनेकाल्त्वम् आदाय अनेकाल्त्वात् सर्वादेशः सिद्धः, पुनः अनेकाल्त्वादेव सर्वादेशः सिद्धः आसीत्। सिद्धग्रहणं व्यर्थमेव। अतः सिद्धग्रहणं व्यर्थं सत् इमां परिभाषां ज्ञापयति। नानुबन्धकृतम् अनेकाल्त्वम् इति परिभाषा इदानीं ज्ञाप्यते। सिद्धग्रहणम् इदानीं तावत् ज्ञापकं भवितुमर्हति। पुनश्च उच्यते कि अयि भो इदानीमपि तावत्
सिद्धग्रहणं व्यर्थं न भवति। सिद्धग्रहणं व्यर्थं सत् परिभाषायाः ज्ञापकं भवितुं नार्हति। कथं ज्ञापकं भवितुं नार्हति? तदानीम् उच्यते स्थानिमदादेशो अनलविधौ इत्यत्रैव अनलविधौ इति पदं वर्तते। अनलविधौ इति निषेधांशः वर्तते। अनलविधौ इति निषेधांशेन अनेकाल्त्वस्य स्थानिनः औष इत्यस्य जद अनेकाल्त्वम् अस्ति तस्य अनेकाल्त्वस्य अनलविधौ इत्यनेन निषेधः क्रियते। अतः अनलविधौ इत्यनेन निषेधात् निषेधो भविष्यति। तर्हि निषेधो भविष्यति तर्हि औकारः आदेशः औकार रूपे आदेशे अनेकाल्त्वं नागमिष्यति। अनेकाल्त्वाभावात् अयम् औकार रूप आदेशः संपूर्णस्य स्थाने भवितुं नार्हति। सिद्धग्रहणं व्यर्थं न भवति। तदर्थं सिद्धग्रहणं सार्थकमेव अनलविधौ इत्यनेन निषेधात्। तदानीम् उच्यते कि अयो अनलविधौ इत्यनेन कस्य कस्य निषेधः क्रियते तत्रापि किञ्चित् विचारणीयम्, अवश्यं विचारणीयम्। तदानीं भूतिकारस्य हार्दभावः अत्यन्तं स्पष्टो भविष्यति। तर्हि अनलविधौ इति निषेधांशेन कस्य कस्य निषेधः क्रियते? तदानीम् उच्यते कि अनलविधौ इत्यनेन तावत् द्वयोः धर्मयोः माने प्रकृते यस्य सम्बन्धः वर्तते अस्मात् कारणात् मया उच्यते। यद्यपि परिष्कारे तावत् बहवः शब्दाः निवेशिताः सन्ति अनलविधौ इत्यस्य परिष्कारे द्वयोः धर्मयोः अस्मात् कारणात् उच्यते। यतोहि प्रकृते तावत् द्वयोः धर्मयोः आवश्यकता भवति। तद्धर्मपर्यन्तमेव वयं गच्छामः। अस्मात् कारणात् द्वयोः धर्मयोः इति मया उच्यते। तर्हि द्वयोः धर्मयोः निषेधः क्रियते। द्वयोः धर्मयोः कयोः द्वयोः धर्मयोः? तर्हि स्थानिनः अलवृत्तिधर्मस्य यदि आदेशे अलवृत्तिधर्मः यदि आदेशे आनीयते तदानीमपि अनलविधौ इत्यनेन निषेधो भवति। अनलविधौ इत्यनेन निषेधः कस्य भवति? स्थानिनः यो हि अलवृत्तिधर्मः स धर्मः आदेशे नानीयते। यदि आदेशे स धर्मः आनीयते तदानीम् अनलविधौ इत्यनेन निषेधो भवति। अस्य उदाहरणमस्ति शुद्ध्युपास्यः। यथा शुद्ध्युपास्यः अत्र सुधय उपास्यः इत्यवस्थायाम् अनच च इति सूत्रेण द्वित्वं भवति। धकारस्य द्वित्वं भवति। तर्हि अत्र इकारस्य स्थाने यकार रूपः आदेशः वर्तते। स्थानिनि इकारे अस्त्वरूपः धर्मः वर्तते। अस्त्वरूपः च धर्मः स च अस्त्वरूपः धर्मः स्थानिनः अलमात्रवृत्तिधर्मः वर्तते। तर्हि अलमात्रवृत्तिधर्मः अश्वधर्मः स च अश्वधर्मः आदेशे नानीयते। अर्थात यकारे नागच्छति अश्वरूपः धर्मः स्थानिवद्भावेन। तर्हि आदेशे नागमिष्यति। तर्हि अनच च इत्यनेन द्वित्वनिषेधो न भवति। द्वित्वं भूत्वा शुद्ध्युपास्यः इति रूपं साधु भवति। तर्हि स्थानिनः अलवृत्तिधर्मस्य निषेधः क्रियते। स्थानिनः अलवृत्तिधर्मः कः अस्ति? तर्हि अश्वधर्मः, हल्त्वधर्मः तथा च यकारत्वधर्मः, वकारत्वधर्मः, इकारत्वधर्मः, अलत्वधर्मः, हल्त्वधर्मः एते सर्वे धर्माः अलमात्रवृत्ति धर्माः सन्ति। यतोहि अलि एव एते धर्माः तिष्ठन्ति। अस्मात् कारणात् एते अलमात्रवृत्ति धर्माः सन्ति। एते अलमात्रवृत्ति धर्माः आदेशे नानीयन्ते। अनलविधौ इत्यनेन निषेधो भवति। एवमेव द्वितीयः धर्मः कः? तर्हि द्वितीयः धर्मः भवति स्थानिनः अलमात्रवृत्ति धर्म घटित धर्मः। अलमात्रवृत्ति धर्म घटित धर्मोपि आदेशे नानीयते। स्थानिनः यदि अलमात्रवृत्ति घटित धर्मः आदेशे स्थानिवद्भावेन
आनीयते तदानीमपि निषेधो भवति अनलविधौ इति सूत्रेण। तर्हि अलमात्रवृत्ति धर्म घटित धर्म कः अस्ति? तर्हि अलमात्रवृत्ति धर्म घटित धर्म तथा अल्तो धर्म तावत् अलमात्रवृत्ति धर्म। तर्हि अलादित्व धर्म, बलादित्व धर्म, हलादित्व धर्म, अलंतत्व धर्म, हलंतत्व धर्म, कित्व धर्म, चित्व धर्म, पित्व धर्म, नित्व धर्म, एते धर्माः अलमात्र वृत्ति घटित धर्माः सन्ति। अलमात्र वृत्ति धर्म युक्त घटित अर्थात युक्त धर्माः सन्ति। तर्हि कत्व धर्मः अलमात्र वृत्ति धर्मः। कत्व धर्मेण युक्ता धर्म कित्व धर्म। तर्हि कित्व धर्म, नित्व धर्म, चित्त धर्म, एकाल्त्व धर्म, अनेकाल्त्व धर्म, हलंतत्व धर्म, एते सर्वे धर्माः अलमात्र वृत्ति घटित धर्माः सन्ति। एते धर्माः अपि आदेशे नानीयन्ते अनलविधौ इत्यनेन निषेधो भवति। तर्हि इदानीं प्रकृते अलमात्र वृत्ति घटित धर्मस्य निषेधो भवति इत्यस्य उदाहरणं किम्? इत्यस्य उदाहरणं वर्तते प्रपठ्य। प्रपठ्य इत्यत्र प्र उपसर्ग पूर्वक पठ धातोः अक्त्वा प्रत्ययो भवति। अक्त्वा प्रत्ययस्य स्थाने समासे अनय पूर्वोक्तो अक्तो लप इति सूत्रेण लबादेशो विधीयते। लबादेशे सति प्रपठ्य इति रूपं सिद्धं भवति। प्रपठ्य इत्यत्र लब आदेशः ज वर्तते, स च लब आदेशः अक्त्वा स्थाने। अक्त्वा ककारस्य संज्ञा भवति, त्वा इति अवशिष्यते। तर्हि त्वा इत्यत्र ब आदौ तकारः वर्तते, बल वर्तते। अतः बलादित्व धर्मः तकारः आदौ अस्ति, अतः बलादित्व धर्मः त्वा इत्यत्र वर्तते। बलादित्व धर्मः स्थानिनः जो ही बलादित्व धर्मः स बलादित्व धर्मः अलमात्र वृत्ति घटित धर्मः। बलत्व धर्मः अलमात्र वृत्ति धर्मः, बलादित्व धर्मः अलमात्र वृत्ति घटित धर्मः। तर्हि अलमात्र वृत्ति घटित धर्मः जो वर्तते बलादित्व धर्मः तस्य धर्मस्य यदि स्थानिवद् भावेन लबादेशे स धर्म यदि आनीयते तदानीं लब अपि बलादि आर्धातुको भविष्यति। तदानीम् आर्धातुकस्य बलादि इति सूत्रेण इडागमापत्तिः स्यात्। अनलविधौ इति सूत्रेण निषेधः क्रियते। अलमात्र वृत्ति घटित धर्मस्यापि अतिदेशो न भवति। अस्मात् कारणात् बलादित्व धर्मस्यापि अतिदेशो न भवति। अतः अस्मात् कारणात् प्रपठ्य इत्यत्र आर्धधातुकस्य बलादेः इति सूत्रेण इडागमो न भवति। तर्हि इत्थं स्पष्टं यत् अलमात्रवृत्ति धर्मस्य यदि अतिदेशः क्रियते तदानीमपि अनलविधौ इत्यनेन निषेधः। अलमात्रवृत्ति धर्म घटित धर्मस्य यदि अतिदेशः क्रियते तदानीमपि अनलविधौ इत्यनेन निषेधो भवति। तर्हि एकं सूत्रमस्ति न लप इति। एकं सूत्रमस्ति न लप इति सूत्रेण प्रधाय इति रूपस्य सिद्धिर्भवति। प्रधाय इति रूपं साधयितुं न लपि इति सूत्रं भगवता पाणिनिना लिखितमस्ति। प्र उपसर्ग पूर्वक दा धातोः अक्त्वा प्रत्यये अक्त्वा इत्यस्य स्थाने समासे अनय पूर्वोक्तो लप इति सूत्रेण लबादेशे प्रदाय इत्यवस्थायां घूमास्था गापा जहातिसां हलि इति एकं सूत्रमस्ति। तेन सूत्रेण दा इत्यस्य जो आकारः तस्य आकारस्य स्थाने इत्व प्राप्तिः वर्तते। तस्य इत्वस्य निषेधः क्रियते न लप इति सूत्रेण। अतः घूमास्था गापा जहातिसां हलि इति सूत्रेण इत्वं न भवति, न लप इति सूत्रेण निषेधात्। न लप इति सूत्रेण इत्व निषेधे सति प्रधाय इति इष्टं रूपं सिद्धं भवति। इति इष्टं रूपं सिद्धं भवति।
तदानीम् उच्यते कि अयि भो प्रदाय प्रधाय इत्यत्र न लप् इत्यत्र इत्वस्य निषेधं कर्तुं न लप् इति सूत्रस्य आवश्यकता नास्ति। कथम आवश्यकता नास्ति? जतो हि घूमास्था गापा जातिसाम हल इति सूत्रेण इत्वं कुत्र विधीयते? घूमास्था गापा जातिसाम हल इति सूत्रेण हलादौ किति हलादौ ङिति इत्वं विधीयते। तर्हि अक्त्वा इत्यत्र कित्वम् अस्ति, लप इति आदेशे कित्वं नास्ति। तर्हि यदि स्थानिवदादेशो अनल विधौ स्थानिवद भावेन यदि लप आदेशे कित्वम् आनीय स्थानिनः कित्वम् आनीय यदि इत्व प्राप्ति वर्तते तद उच्यते तद वक्तुं न शक्यते। कथं वक्तुं न शक्यते? जतो हि कित्व धर्मः मया पूर्वमेव उक्तं कि कित्व धर्मः कितिसो धर्मः कित्व धर्मः नित्व धर्मः चित्व धर्मः पित्व धर्मः एकात्व धर्मः अनेकात्व धर्मः इति सर्वे धर्माः अलमात्र वृत्ति घटित धर्माः सन्ति। तर्हि अलमात्र वृत्ति घटित धर्मस्यापि निषेधः क्रियते अनल विधौ सूत्रेण। अतः अनल विधौ सूत्रेण निषेधात् कित्व धर्मः आगन्तुं न शक्यते। अतः इत्व प्राप्तिरेव नास्ति। इत्व प्राप्तिर्नास्ति तर्हि न लपित सूत्रं किमर्थं विहितं? तदानीं न लपित सूत्रमपि एवं रीत्या यथा इदानीं मया उक्तं तद्रीत्या व्यर्थं भवति। न लपि इति सूत्रम् एव व्यर्थं सत् एकं वचनम् एकं नियमं पुनः पुनः न लपि इति सूत्रं ज्ञापयति। किं ज्ञापयति? कि अनल विधौ इति सूत्रेण अनुबंध कार्ये निषेधो न भवति। यदि अनुबंध कार्ये अनल विधौ इति निषेधः न प्रवर्तते। अनुबंध कार्यं कित्व धर्मः पित्व धर्मः चित्व धर्मः नित्व धर्मः एते समेपि धर्माः अनुबंध धर्माः सन्ति। अतः अनुबंध कार्ये अनल विधौ इति निषेधो न प्रवर्तते इति न लपित सूत्रं व्यर्थं सत् ज्ञापयति। इदानीं सिद्धग्रहणमपि व्यर्थं सत् इदानीं ज्ञापयितुं शक्यते। कथं? तर्हि अनेकाल्पजर्व एवं प्रकृतेपि इदानीम् अस्माकं न लपित सूत्रेण एकम् अपरमपि ज्ञापकं सिद्धम्। अनल विधौ इति कित्व अनल विधौ सूत्रेण अनुबंध कार्ये निषेधो न भवति। अनुबंध कार्ये अनल विधौ निषेधो न प्रवर्तते। इदानीम् अस्माकं सिद्धग्रहणं व्यर्थं भवितुमर्हति। इदानीं सिद्धग्रहणम् अनेन ज्ञापनेन सिद्धं भविष्यति। कथं सिद्धं भविष्यति? तर्हि औस इत्यत्र जः अनेकार्थ धर्मः स अनेकार्थ धर्मः अपि सकार रूपम अनुबंधम आदाय वर्तते। अनुबंधम आदाय अस्ति। अस्मात् कारणात् अनुबंध धर्मः अनेकार्थ तथा च इदमपि ज्ञातव्यम्। अनेकार्थ धर्मः अलमात्र वृत्ति धर्म घटित धर्मः अलमात्र वृत्ति धर्म घटित धर्मः अनेकार्थ धर्मः अस्ति। मया पूर्वम् उक्तमासीत्। तर्हि अनेकार्थ धर्मः अलमात्र वृत्ति घटित धर्मः। अतः अनल विधौ इति सूत्रेण यथा प्रदाय इत्यत्र अनल विधौ प्रदाय इत्यत्र कित्व धर्मस्य यदा आनयनं क्रियते तदानीम् अनल विधौ इत्यनेन निषेधो न भवति। तद्वत् अत्रापि औस इत्यत्र जो ही अनेकार्थ धर्मः स धर्म यदा औकार रूपे आदेशे आनीयते तदानीं स अनल विधौ इत्यनेन निषेधः भवितुं नार्हति। एवं अनेकार्थत्वात् सर्वादेशः सिद्धः। सर्वादेशः यदा सिद्धः तदानीं सिद्धग्रहणं व्यर्थं सत्। इदानीं परिभाषायाः ज्ञापनं कर्तुं शक्यते। परिभाषायाः इदानीं नानुबन्धकृतमनेकाल्त्वम् इति परिभाषायाः ज्ञापनम् इदानीं भविष्यति। अतः सिद्धग्रहणं व्यर्थं
व्यर्थमेव इति मूलस्य भूतिकारेण अयं हार्दः भावः खलु प्रकाशितः। मूलकारस्य जः भावः आसीत् अनेकाल्त्वात् सर्वादेशः सिद्धः आसीत् इति मूलकारस्य हार्दः भावः प्रकाशितः। इदानीं मान्याः पुनः भूतिकारस्य वैशिष्ट्यं पश्यन्तु। तर्हि एवकारः अप्यर्थकः, एवकारः निर्धारणार्थकः नास्ति इति प्रतिपादितं। मान्याः इदानीं दादि विषये पश्यन्तु। अग्रे लिखति नागेशः दादि विषये तु सर्वादेशत्वं विना अनुबन्धत्वस्यैव अभावेन आनुपूर्व्यात् सिद्धम् इति इमां पंक्तिम् आदाय इदानीं किञ्चित् उच्यते। मान्याः नानुबन्धकृतमनेकाल्त्वम् इति परिभाषा यदा ज्ञाप्यते तदानीम् एकः अपरः दोषः समागतः। स च दोषः कः? स च दोषः दादि विषये वर्तते। दादि विषये कीदृशः दोषः वर्तते? तदानीम् उच्यते कि दादि विषये भविता इत्यत्र भूधातोः ति प्रत्यये भूति तासि भूतास्ति इडागमे भूईतास्ति गुणे अवादेशे भवितास्ति इत्यवस्थायां लुटः प्रथमस्य डारौरसः इति सूत्रेण डा आदेशो भवति। अयं डा आदेशः अनेकाल्चित् सर्वस्य इति सूत्रेण संपूर्णस्य तिपः स्थाने भवति। संपूर्णस्य तिपः स्थाने अयं डा आदेशः। तदानीम् उच्यते कि संपूर्णस्य तिपः स्थाने अयं डा आदेशः कथं भविष्यति? यतोहि इदानीम् अस्माकम् एका परिभाषा वर्तते, सा परिभाषा नानुबन्धकृतमनेकाल्त्वम्। तर्हि अनुबन्धं निष्कास्य अस्माभिः द्रष्टव्यम्। यदि अनेकाल अस्ति तर्हि अनेकाल्त्वात् सर्वादेशः भवितुमर्हति। तर्हि भविता इत्यत्र डा इत्यत्र डकार रूपः च अनुबन्धः वर्तते। तम् अनुबन्धं निष्कास्य यदि वयं पश्यामः तर्हि डा अनेकाल न भवति। अतः अने परिभाषायाम् अस्यां सत्यां डा अयम् आदेशः संपूर्णस्य तिप प्रत्ययस्य स्थाने भवितुं नार्हति। कथं संपूर्णस्य तिप प्रत्ययस्य स्थाने अयं डा आदेशः? तदर्थमेव पंक्ति लिखिता नागेशेन कि दादि विषये तु सर्वादेशत्वं विना अनुबन्धत्वस्यैव अभावेन। अर्थात् दादि विषये किं भविष्यति? तर्हि लुटः प्रथमस्य डारौरसः इति सूत्रं प्रत्ययः इत्यस्य अधिकारे नास्ति। प्रत्ययः इत्यस्य अधिकारे नास्ति। चूटु इति सूत्रेण प्रत्ययस्य आदिजः डकारः वर्तते, तस्य संज्ञा चूटु इति सूत्रेण भवति। डा लुटः प्रथमस्य डारौरसः इति डा लुटः प्रथमस्य डारौरसः इति सूत्रं प्रत्याधिकारे नास्ति। यावत् तिप प्रत्ययस्य स्थाने अयं डा आदेशः न स्यात् तावत् प्रत्यादित्वमेव डकारे न स्यात्। डकारस्य संज्ञा एव न स्यात्। अतः डकारस्य संज्ञा न स्यात् तर्हि इतसंज्ञकत्वरूपम् अनुबन्धत्वमेव न स्यात्। अतः इतसंज्ञकत्वरूप अनुबन्धत्वाभावात् परिभाषाया विषय एव न भविष्यति। तर्हि परिभाषाया विषयो न भविष्यति तर्हि तदानीम् अनेकाल्त्वम् आदाय सर्वादेशो भविष्यति। इदमेव उच्यते सर्वादेशत्वं विना अनुबन्धत्वस्यैव अभावेन। अर्थात् यदा संपूर्णस्य तिप प्रत्ययस्य स्थाने डादेशः भविष्यति तदानीम् अनुबन्धत्वम्, और यदा अनुबन्धत्वं तदानीं परिभाषायाः विषयः, और ततः प्राक् परिभाषायाः विषयः नास्ति। अतः अनेकाल्त्वात् सर्वादेशो भविष्यति। संपूर्णस्य तिप प्रत्ययस्य स्थाने सर्वादेशो भविष्यति, न कश्चन दोषः। तदानीम् उच्यते कि अयि भो इतसंज्ञकत्वम् अनुबन्धत्वं यदस्ति, इतसंज्ञकत्वम् अनुबन्धत्वम् इति तु प्राचीनानां वैयाकरणानां मतमस्ति।
इत संज्ञा योग्यत्वम अनुबंधत्वम नव्यानां वैयाकरणानां ग्रंथकारस्य च वर्तते। ग्रंथकारस्य मतं किम् इत संज्ञा योग्यत्वम अनुबंधत्वम दकार संपूर्णस्य तिपः स्थाने भवनात् प्रागेव इत संज्ञा योग्यत्वम अस्ति एव दकारे। अतः इत संज्ञा योग्यत्व रूपम अनुबंधत्वम आदाय नानुबंधकृतमने कालत्वम इति परिभाषायाः विषयो भविष्यति। परिभाषायाः विषय चेत भविष्यति दादि विषये भी परिभाषा प्रवर्तते तदानीं कथम दादि विषये तु सर्वादेशत्वं बिना अनुबंधत्वस्य अभावेन आनुपूर्व्यात् सिद्धम् इति नागेशेन कथम लिखितं तदानीम् उच्यते। तदानीं भूतिकारस्य वैशिष्ट्यं द्रष्टुं शक्यते। भूतिकारेण किं लिखितं? भूतिकारेण लिखितं यत् बिना योगे द्वितीया विभक्तिरेव भवति इति एवं नास्ति। बिना योगे द्वितीया विभक्तिरपि भवति तृतीया विभक्तिरपि भवति। अर्थात् सूत्रमस्ति पृथक् विनानाभिस्तृतीयान्यतरस्याम्। तर्हि बिना योगे तृतीया विभक्तिरपि भवति द्वितीया विभक्तिरपि भवति। तर्हि यत्र द्वितीया विभक्ति सर्वादेशत्वं विना तर्हि सर्वादेशत्वम् इत्य द्वितीया विभक्ति। तर्हि सर्वादेशत्वम् इत्यनेन साकं बिना इत्यस्य सम्बन्धः नास्ति। भूतिकारः वदति कि यत्र तृतीया अस्ति तेन तत्र सम्बन्धः वर्तते। तृतीया कुत्र अस्ति? अनुबन्धत्वाभावेन। अनुबन्धत्वाभावेन इत्यत्र तृतीया विभक्ति। तर्हि अनुबन्धत्वाभावेन इत्यनेन साकं बिना इत्यस्य अन्वयः वर्तते। तर्हि इदानीं नागेशस्य मते अपि पंक्तिः समीचीना भविष्यति। कथं पंक्तिः समीचीना? तर्हि सर्वादेशत्वम् इत्यत्र प्रथमा विभक्ति तथा च अनुबन्धत्वाभावेन बिना। तर्हि बिना इत्यस्य अनुबन्धत्वाभावेन इत्यनेन साकम् अन्वयः कर्तव्यः। तर्हि अनुबन्धत्वा दादि विषये तु अनुबन्धत्वाभावेन बिना अर्थात् अनुबन्धस्य सत्वात् अनुबन्धत्वाभावेन बिना तर्हि अनुबन्धस्य सत्वात् तर्हि अर्थात् इत संज्ञा मा भूत् ततः प्रागेव अनुबन्धत्वं भवेत् दकारस्य। तर्हि अनुबन्धस्य सत्त्वेपि अनुबन्धत्वाभावेन विना अर्थात् अनुबन्धस्य सत्त्वात् किं भविष्यति? तर्हि अनुबन्धस्य सत्त्वात् आनुपूर्व्यात् सर्वादेशत्वं सिद्धम्। आनुपूर्व्यात् अर्थात् दा आ इति कारिकायानुपूर्वी तदानीम् आकारस्य प्रश्लेषः विहितः अस्ति। अर्थात् दा आ इति दा। तर्हि तदानीम् आकार प्रश्लेषम् आदाय सर्वादेशः भविष्यति। तर्हि दा आ इति दा इति आनुपूर्व्यात् सर्वादेशत्वं सिद्धम् इत्यनेन प्रकारेण अन्वयः कर्तव्यः तदानीम् इति भूतिकारस्य वैशिष्ट्यं। भूतिकारस्य वैशिष्ट्यं पुनः एकवारं पश्यन्तु भवन्तः। भूतिकारेण अभावेन इत्यनेन साकं बिना इत्यस्य अन्वयं विधाय इदानीं पंक्तिः समीचीना वर्तते इति प्रतिपादितम्। इदानीं पुनः भूतिकारेण उच्यते कि अयि भो यथा पंक्तिरस्ति तथापि साधुत्वं भवितुमर्हति। यथा पंक्तिरस्ति तथा अपि नागेशमते तावत् पंक्तिः समीचीना वर्तते। कथं समीचीना? अर्थात् दादि सर्वादेशत्वं बिना इत्यस्य सर्वादेशत्वम् इत्यनेन साकम् अन्वयः स्यात् तदानीमपि पंक्तिः समीचीना भविष्यति। कथं समीचीना भविष्यति? तदानीम् उच्यते कि अयि भो किं भविष्यति? नागेशस्य मते इति संज्ञायोग्यत्वरूपम् अनुबन्धत्वं वर्तते। इदानीं नागेशस्य मते परिभाषायाः विषयः भविष्यति। दादि विषयः अपि परिभाषायाः विषयः भविष्यति। तर्हि किं भविष्यति? तर्हि उच्यते कि दादि विषये
नानुबन्धकृतमने कालत्वम् इति परिभाषायाम् उपजीव्यं किमस्ति, जनकं किमस्ति, कारणं किमस्ति तदानीम् उच्यते यावत् कालपर्यन्तम् अनुबन्धत्वज्ञानं न स्यात् तावत् कालपर्यन्तम् नानुबन्धकृतमने कालत्वम् इति परिभाषायाः प्रवृत्तिरपि न स्यात्। यावत् न अनुबन्धत्वज्ञानं न स्यात् अनुबन्धत्वज्ञानानन्तरं परिभाषायाः प्रवृत्तिः, तर्हि यदि प्रकृते अर्थात दादि विषये नानुबन्धकृतमने कालत्वम् इति परिभाषा प्रवर्तेत इति परिभाषायाः यदि प्रवृत्तिः स्यात् तदानीं किं भविष्यति, तदानीं नानुबन्धकृतमने कालत्वम् इति परिभाषायां सत्यां दा आदेशः डकारं निष्कास्य वयं पश्यामः यत् अनेकाल वर्तते अनेकाल वा नास्ति। तदानीम् उच्यते कि डकारं निष्कास्य यदि वयं पश्यामः तर्हि अनेकाल नास्ति, अनेकाल नास्ति तर्हि कथं, तर्हि किं भविष्यति, तर्हि सम्पूर्णस्य टिपः स्थाने अयं दा आदेशः भवितुं नार्हति। कस्य स्थाने अयं भविष्यति, तर्हि इकारस्य अन्त्यस्य स्थाने अन्त्यस्य इकारस्य स्थाने अयं डा आदेशः भविष्यति। यदि अन्त्यस्य इकारस्य स्थाने अयम् आकारः स्यात् अयं डा आदेशः स्यात् तदानीं सो अनुबन्ध डकार रूपं यद् अनुबन्धत्वम् अस्ति तस्य अनुबन्धत्वस्य विघातिका इयं परिभाषा स्यात्। अर्थात यदि नानुबन्धकृतमने कालत्वम् इति परिभाषा प्रवर्तेत तदानीम् अन्त्यस्य इकारस्य स्थाने डा आदेशः स्यात्। डा आदेशः यदि अन्तस्य स्थाने सम्पूर्णस्य टिपः स्थाने न स्यात् तदानीं डकारस्य अनुबन्ध प्रत्यादित्वाभावात् अनुबन्धत्वम् एव न स्यात्। अतः सोपजीव्य अनुबन्धत्वस्य विघातिका इदानीं नानुबन्धकृतमने कालत्वम् इति परिभाषा स्यात्। तदानीं सन्निपात लक्षणो विधिर निमित्तं तद्विघातस्य इति परिभाषाया एव नानुबन्धकृतमने कालत्वम् इति परिभाषाया प्रवृत्तिर् न भविष्यति। तदेव उच्यते सर्वादेशत्वं विना अनुबन्धत्वस्यैव अभावेन। अर्थात डकारस्य इति संज्ञा एव न स्यात्। यदि अन्तस्य स्थाने स्यात् तर्हि डकारस्य इति संज्ञा एव न स्यात्। डकारस्य इति संज्ञा न स्यात् तर्हि अनुबन्धत्वं न स्यात्। अनुबन्धत्वस्यैव आनपूर्व्यात् सिद्धम्। अर्थात डा इत्याकारिका यानपूर्वी तया आनपूर्व्या सिद्धम्। इदानीं भूतिकारेण डा इत्याकारिका यानपूर्वी तया आनपूर्व्या सिद्धम् इति जभाव इति मूलस्य यः भावः हार्दः भावः तं भावमपि भूतिकारः प्रतिपादितवान्। भूतिकारस्य इदं तावत् वैशिष्ट्यमस्ति। इत्थं भूतिकारस्य महत्त्वं वर्तते। भूतिकारेण यत् व्याख्यातं तस्य अत्यन्तं महत्त्वं वर्तते इति मन्ये। इदानीं समयः जातः, यद्यपि केचन अंशाः अवशिष्टाः सन्ति तथापि इदानीं मन्ये समयः जातः। अस्मात् कारणात् ये अत्र अध्यक्षपादाः सन्ति गुरुकल्पाः श्रीमन्तः आचार्याः काशी हिंदू विश्वविद्यालयस्य सम्पूर्णेऽपि भारते लब्धप्रतिष्ठाः आचार्याः गुरुकल्पाः रमाकान्त पाण्डेय महोदयाः तेषां चरणयोः प्रणतिततिं प्रणामाञ्जलिं समर्प्य अथ च अस्माकं गुरूणाम् आचार्य राम मनोहर मिश्र गुरुचरणानां कमलचरणयोः स्वकीयां प्रणामाञ्जलिं अथ च प्रणतिततिं विनिवेद्य अथ च ये संयोजकाः सन्ति संस्कृतशौर्यम् इति फेसबुक पटलस्य तेषां कृते अपि धन्यवादं वितीर्य विरमामि विस्तरात्। जयतु संस्कृतं, जयतु भारतं,
जे अत्र अस्माकं वरिष्ठाः सन्ति तेषां कृते तेभ्यः जे च अनुजाः सन्ति तेषां कृते शुभाशिषं प्रकल्प्य विरमामि। धन्यवादः। अस्तु, प्रणामाः सर्वेभ्यः, प्रणामाः। ए बिट्टू, बिट्टू, हाँ अस्तु। ए बिट्टू, बिट्टू, अरे बंद कर लो, बंद कर दो, बंद कर दो, बंद कर दो। बंद हो गया? हो गया व्याख्यान।